मम ध्वनिः सम्यक् श्रूयते खलु? एवमेवं। श्रीगुरुभ्यो नमः। श्रीशङ्कराचार्यनवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुरुवे कमपि प्रयत्नम्। अष्टमः श्लोकः अस्माभिः प्रारब्धः आसीत्। तत्र जाग्रदवस्थायाः, स्वप्नावस्थायाः एवं सुषुप्त्यवस्थायाश्च विवेकः कथम् इति प्रदर्शितः। एवमेव जगति पदार्थभेदः कथम् इति विभागः अपि प्रारब्धः आचार्येण। तथा च समग्रः अपि प्रपञ्चः द्विधा विभक्तो वर्तते, दृग्रूपः दृश्यरूपश्च इति। दृग्रूपे पदार्थे आत्मनः औपाधिकभेदेन त्रयः प्रकाराः प्रदर्शिताः आसन्, यथा ईश्वरः, जीवः, साक्षी इति। यत्र तु बिम्बेश्वरवादः अङ्गीक्रियते तस्मिन् मते ईश्वरः एव साक्षी भवति इत्यतः ईश्वरः जीवः इति द्विधा एव दृशः विभागः प्रदर्शितः। एवं दृश्यपदार्थस्यापि निरूपणम् अवश्यं करणीयम् इत्युक्त्वा दृश्यपदार्थस्य उपन्यासेन स्वप्नपदार्थ उपन्यासवत् वैयर्थ्यं नास्ति, उपासनादिषु तस्य उपयोगः भवति इति विचारः प्रारब्धः आसीत्। स च विचारः अनुवर्तते। तत् पश्यामः। अविद्या तद्व्याप्य तत्कार्यात्मकः प्रपञ्चः दृश्यपदार्थः तस्य अपारमार्थिकत्वे अपि व्यावहारिकसत्त्व अभ्युपगमात् न स्वाप्निकपदार्थवत् निरूपणं व्यर्थम्। उपासनावत् उपासनादौ उपयोगात् इति पर्यन्तं जातम्। तथा च अयं दृश्यपदार्थः कति प्रकारकः इति प्रश्ने सति आचार्यैः निरूपणं क्रियते। सोऽपि त्रिविधः। यथा दृक्पदार्थः त्रिविधत्वेन निरूपितः, तथा दृश्यपदार्थोऽपि त्रिविधः वर्तते, त्रिप्रकारकः इत्यर्थः। के ते भेदाः इति चेत् अव्याकृत मूर्त अमूर्तभेदात् अयं त्रिविधः इति उच्यते। अमूर्तः, मूर्तः, अव्याकृतः एते त्रयः दृश्यपदार्थस्य भेदाः सन्ति। तत्र प्रथमः पदार्थः अस्ति अव्याकृतः। साभासा अविद्या एव अव्याकृतशब्देन इह विवक्षिता वर्तते। साभासा अविद्या नाम चित्प्रतिबिम्बसहिता इत्यर्थः। इयम् अविद्या यदा चैतन्यप्रतिबिम्बेन सहिता भवति तदानीं साभासा इत्युच्यते। तथा च आभाससहिता इयम् अविद्या एव अव्याकृतशब्देन विवक्षिता। एवं सूक्ष्मः प्रपञ्चः अमूर्तपदार्थत्वेन विवक्षितो भवति। स्थूलः व्यवह्रियमाणः अनुभूयमानश्च प्रपञ्चः मूर्तदृश्यपदार्थत्वेन विवक्षितः अस्ति। क्रमेण तस्य विस्तरः क्रियते, पश्यामः। तत्र नाम अव्याकृत मूर्त अमूर्तपदार्थेषु साभास अविद्या मूर्तामूर्तप्रपञ्च बीजशक्तिभूता, बीजशक्तिरूपा इति पङ्क्तिः। साभासा विद्या इत्यस्य व्याख्यानम् इदानीमेव कृतवान्। आभासः चैतन्याभासः, चैतन्यस्य प्रतिबिम्बः इत्याशयः वर्तते। चैतन्यप्रतिबिम्बसहिता इयम् अविद्या एव अव्याकृतपदार्थत्वेन विवक्षिता वर्तते। अस्याः किं स्वरूपम् इति चेत् मूर्तामूर्तप्रपञ्चबीजशक्तिरूपा इयम्। यथा पूर्वमुक्तं, मूर्तः प्रपञ्चः
स्थूलः अमूर्तश्च सूक्ष्मः यः वर्तते अनयोः उभयोः अपि प्रपञ्चयोः कारणात्मना बीजं नाम कारणमित्यर्थः तत्कारणशक्तिरूपेण इयं साभासा अविद्या तिष्ठति तदुपादानत्वेन एव समग्रस्य प्रपञ्चस्य सृष्टिः निरूपणीया भवति अतः इयं व्यवस्था तदजन्यत्वेपि तन्निवृत्तौ निवर्तमानत्वेन तद्व्याप्यैः चैतन्य तत्सम्बन्ध जीवेश्वर विभाग चिदाभासैः सह अनादित्वात् अव्याकृतम् इत्युच्यते इयम् आभासहिता अविद्या अव्याकृतम् इत्युच्यते अस्याश्च व्याप्तिः वर्तते यद्यपि दृश्यत्वेन अस्य जन्म न वर्तते अविद्या अनादिपदार्थः इति वेदान्तसिद्धान्तेषु प्रसिद्धः कश्चन सिद्धान्तः तर्हि इयं कथं जायते इति चेत् अस्य जनिः अपि औपाधिकी इति वक्तव्यम् अविद्यायाः जन्यत्वं नास्ति चेदपि यदा चित्प्रतिबिम्बसहिता भवति तदानीम् अन्यः सकलः अपि प्रपञ्चः येनया सह उपस्थितो भवति अतः इयं साभासत्वेन विवक्षिता अत्र वर्तते अतः अजन्यत्वेपि अविद्यात्वेन अस्याः अनादित्वमेव अङ्गीक्रियते इति कृत्वा अजन्यत्वम् उच्यते इयम् अजन्या चेदपि तन्निवृत्तौ यदा साभासायाः अविद्यायाः निवृत्तिर्भवति तदानीं समग्रः अपि प्रपञ्चः निवर्तते अतः अविद्यानिवृत्तौ प्रपञ्चनिवृत्तिः साभास अविद्यासत्त्वे प्रपञ्चसत्त्वम् इति व्याप्तिं गृहीत्वा इदम् अव्याकृतम् इति शब्देन विवक्षितम् उच्यते तद्वदन्ति निवर्तमानत्वेन तद्व्याप्त्यैः यदा यदा साभासा अविद्या तदा तदा चैतन्य तत्सम्बन्ध जीव ईश्वर विभाग चिदाभासाः पश्यन्तु यदा एव अविद्यापूर्वकः भवति अयं प्रपञ्चः अथवा चैतन्यम् अविद्यासहितं भवति तदानीमेव चैतन्यतत्सम्बन्धः चैतन्यतत्सम्बन्धो नाम अविद्या च चैतन्ययोः सम्बन्धः इति विवक्षितः एवं तदानीमेव जीवः तदानीमेव ईश्वरः इति एते विभागाः कल्प्यन्ते जीव ईशो विशुद्धाचित् तथा जीवेशयोर्भिदा अविद्या तच्चितोर्योगः षडस्माकमनादयः इत्यत्र चैतन्य अविद्ययोः अपि सम्बन्धः अनादिः इत्येव उच्यते परन्तु इदं कालिक कार्यकारणभावसम्बन्धेन यदा साभासा विद्या भवति तदानीमेव जीवः इति औपाधिकः भेदः ईश्वरः इत्यौपाधिकः भेदः अविद्याचैतन्योः सम्बन्धः इत्यपि औपाधिकः भेदः तदानीमेव कल्प्यते यदा अविद्यायाः नाशो भवति तत उत्तरम् एतेषाम् अभावः दृश्यते इति कृत्वा तत्र कार्यकारणभावम् अङ्गीकर्तुं शक्नुमः तेषाम् अजन्यत्वम् अङ्गीकृत्यापि एवं निर्वाहः कर्तुं शक्यते इति उच्यते तादृशी इयं चैतन्यप्रतिबिम्बसहिता अविद्या अव्याकृतम् इति शब्देन प्रकृते विवक्षितः अत्र व्याप्यव्यापकभावः अर्थात् व्याप्तिः सम्यक् गृहीतव्या यदा यदा चैतन्यतत्सम्बन्धादिकं भवति तदा तदा अविद्या इति व्याप्तेः स्वरूपम् इयञ्च कालिकव्याप्तिः इति न विस्मर्तव्यम् चैतन्यतत्सम्बन्धो नाम चिदविद्ययोः सम्बन्धः जीवेश्वरविभागस्तु पूर्वमेव निरूपितः एवम् अव्याकृतपदार्थस्य निरूपणं सूक्ष्मरूपेण कृतम् अग्रे पश्यामः पुनः पङ्क्तिं पठामि तदजन्यत्वेपि तन्निवृत्तौ निवर्तमानत्वेन अविद्यानिवृत्तौ निवर्तमानत्वेन तद्व्याप्यैः अव्याकृत अविद्याव्याप्यैः चैतन्यतत्सम्बन्ध जीव ईश्वर विभाग चिदाभासैः सह अनादित्वात् अव्याकृतम् इत्युच्यते अयञ्च अव्याकृतपदार्थः ईश्वरोपाधिः इदं पूर्वमपि उक्तम् अविद्योपाधिकं चैतन्यम् ईश्वरः इति तस्य ईश्वरस्य यः उपाधिः सः एव अत्र अव्याकृतपदेन विवक्षितः भवति
सा च स्वयं जडापि अजडेन चिदाभासेन उज्ज्वलिता पूर्वपूर्वसंस्कारजीवकर्मप्रयुक्ता सती शब्दस्पर्शरूपरसगन्धात्मकानि आकाश वायु तेज तेजो जल पृथिव्याख्यानि पञ्चमहाभूतानि जनयति। पश्यन्तु, इतः परं सृष्टिप्रक्रियायाः प्रारम्भः निरूपणस्य प्रारम्भः भवति। यथा पूर्वमुक्तं दृश्यप्रपञ्चस्य पूर्णस्य निरूपणम् अत्र क्रियते। तथा च दृश्यप्रपञ्चः यः मूर्त अमूर्तत्वेन विवक्षितः अस्ति तस्य क्रमः कश्चन निरूपणीयः। स च क्रमः औपनिषदः क्रमः। उपनिषत्सु यथा सृष्टिः निरूप्यते तथा अत्र औपनिषदं क्रमं मनसि निधाय निरूपणं दृश्यते। दृश्यः प्रपञ्चः त्रिविधः इत्युक्तम्, अव्याकृतः, मूर्तः, अमूर्तश्चेति। अत्र अमूर्तात् अविद्यारूपात् पञ्चमहाभूतानि उत्पद्यन्ते। आकाशः, वायुः, तेजः, जलं, पृथिवी इति तत्र क्रमः। अनेन क्रमेणैव वयम् उपनिषत्सु सृष्टिविचारं द्रष्टुं शक्नुमः। तैत्तरीयोपनिषदि तस्माद्वा एतस्मादात्मना आकाशः सम्भूतः, आकाशाद्वायुः, वायोरग्निः, अग्नेरापः, अद्यः पृथिवी इति श्रूयते। सर्वस्यापि भूतस्य प्रत्येकं कश्चन विशिष्टः गुणः अस्ति। स च शब्दः, स्पर्शः, रूपं, रसः, गन्धः इति रूपः। परन्तु सूक्ष्मभूतानि इति कृत्वा एतेषाम् उत्पत्तिकाले व्यवहारयोग्यता न भवति। अतः एतानि शब्दस्पर्शरूपरसगन्धात्मकानि आकाशवायुतेजोजलपृथिव्याख्यानि पञ्चमहाभूतानि एतानि इयम् अविद्या जनयति। अत्र प्रश्नः भवितुमर्हति, स्वयम् अविद्या तु जडरूपा वर्तते, कथम् एतानि जनयति इति। अतः हेतुगर्भतया विशेषणं प्रयुक्तं चिदाभासेन उज्ज्वलिता। अस्याम् अविद्यायां चैतन्यसाहित्यमस्ति, चैतन्यप्रतिबिम्बस्य साहित्यमस्ति। चैतन्यस्य प्रतिबिम्बः अपि चैतन्यवदेव प्रबलः। अतः चैतन्ये तु एतादृशं सामर्थ्यम् अस्ति इति कृत्वा यदा इयं जडा अपि अविद्या चैतन्याभासेन सहिता भवति तदानीम् एतानि भूतानि स्रष्टुं समर्था भवति। यदा सृजति तत्र सर्वेषामपि जीवानां कर्माणि परिवीक्ष्य तत्तज्जीवानुकूलेन सृजति इति अपि कश्चन विचारः अवश्यमत्र स्मर्तव्यः इति कृत्वा अत्र उक्तं पूर्वपूर्वसंस्कारजीवकर्मप्रयुक्ता। यथा जीवः अनादिः तथा तस्य कर्माणि अपि अनादिभूतानि। तथा च पूर्वपूर्वकर्मणां ये ये संस्काराः भवन्ति तैः संस्कारैः सहिता सती इयम् अविद्या महाभूतानां सृष्टिं करोति इति विवेकः। तथा च क्रमेण पूर्वं पूर्वं प्रति उत्तरम् उत्तरं कार्यं भवति, उत्तरम् उत्तरं भूतं प्रति पूर्वं पूर्वं कारणं भवति इति अपि विवेकः करणीयः। स च विवेकः अग्रिमपङ्क्तौ आचार्यैः निरूपितः। तत्र पूर्वपूर्वभूतभावापन्नायाः अविद्यायाः उत्तरोत्तरं प्रति कारणत्वात् पूर्वपूर्वभूतगुणानाम् उत्तरोत्तरभूतेषु अनुप्रवेशः। अत्र आकाशः आदौ जायते, ततश्च वायुः अर्थात् आकाशाद् वायुः, वायोः सकाशात् तेजसः उत्पत्तिः, तेजसः सकाशात् अपाम् अर्थात् जलस्य उत्पत्तिः, जलाच्च पृथिव्याः उत्पत्तिः इति क्रमः। अत्र पूर्वं पूर्वं कारणमिति कृत्वा कारणगताः धर्माः कार्येपि प्रविशन्ति इति कश्चन नियमः वर्तते। तर्हि आकाशस्य विशिष्टः गुणः भवति शब्दः, सः तत्कार्यभूते वायौ प्रविशति। वायोः विशिष्टः गुणः भवति स्पर्शः, स च स्पर्शः शब्देन समं तत्कार्यभूते अग्नौ प्रविशति। अतः आकाशे शब्दः एव एकः गुणः, वायौ शब्दः स्पर्शश्च गुणः। एवं क्रमेण अग्नेः विशिष्टः गुणः भवति रूपं, पूर्वयोः कारणगुणयोः अपि प्रवेशः भवति इति कृत्वा अग्नौ त्रयः गुणाः,
शब्दः स्पर्शः रूपमिति। ततः त्रयः गुणाः अप्सु प्रविशन्ति। अपां चत्वारः गुणाः शब्दस्पर्शरूपरसाः। ते च सर्वे क्रमेण जलकार्यभूते भूमौ प्रविशन्ति। अतः पृथिव्यां पञ्चगुणाः सन्ति। गुणाधिक्ये स्थौल्याधिक्यम् इत्यपि नियमः अत्र अवलोकयितुं शक्यते। यथा यथा अधिकाः गुणाः भवन्ति तथा तथा धर्मिणः स्थौल्यं वर्धते। अतः अत्यन्तं सूक्ष्मः आकाशः, महती च पृथिवी इति विवेकः। इत्थम् एतेषां भूतानाम् उत्पत्तिः अस्माभिः क्रमेण दृष्टा भवति। पुनः पङ्क्तिं पठामि। तत्र पूर्वपूर्वभूतभाव आपन्नायाः अविद्यायाः, अविद्या तत्तत् कार्यात्मना परिणमते, अतः भूतभावापन्ना इत्युक्तम्। सा एव अविद्या उत्तरम् उत्तरं कार्यं प्रति कारणीभूता भवति इति कृत्वा पूर्वपूर्वगुणानां कारणगुणः कार्ये प्रविशति इति उत्तरोत्तरभूतेषु अनुप्रवेशः। एवम् इदानीं पञ्चमहाभूतानाम् उत्पत्तिः निरूपिता। पञ्चभूतानाम् उत्पत्त्यनन्तरम् अन्यः कश्चन पदार्थः तमोरूपः अविद्यासकाशादेव उत्पद्यते। अयम् अतिरिक्तः कश्चन पदार्थः न वा इत्यत्र बहवः विचाराः दृश्यन्ते। अत्र न्यायादिदर्शनेषु अस्य अतिरिक्तपदार्थस्वरूपत्वं न अङ्गीक्रियते, परन्तु मीमांसकेषु अयम् अङ्गीकारः अस्ति इति कृत्वा तस्य प्रदर्शनं कुर्मः। प्रामाणिकमित्येव अत्र निरूपणं क्रियते। अतः अत्र आचार्यैरपि तस्य निरूपणं कृतं वर्तते। अन्धकारः अविद्यातः उत्पद्यते, स च अन्धकारः तेजोभावरूपः इति नैयायिकाः वदन्ति, परन्तु सः अन्धकारः तमोरूपी पदार्थः भावरूपः एव। तस्य व्याख्यानं कुर्वन्ति। एवम् अविद्यातः एव अन्धकारोऽपि भावरूपः एव आवरणात्मा चाक्षुषज्ञानविरोधी आलोकनाश्यश्च झटिति महाविद्युदादिवत् आविर्भवति तिरोभवति च इति सिद्धान्तः। अन्धकारस्य वयम् अनुभवं प्राप्तवन्तः एव स्मः। नीलं तमश्चलति इत्यादि प्रतीतयः अपि सन्ति। अस्य अन्धकारस्य स्वरूपं वर्णयन्ति। अयं भावरूपः, तेजोभावत्वम् अत्र न वक्तव्यं, स्वयमेव अयं भावपदार्थः। आवरणात्मा, आत्मा इति शब्दस्य स्वरूपमित्यर्थः। आवरणमेव स्वरूपं यस्य अन्धकारस्य सः आवरणात्मा भवति। अयमस्ति चेत् अन्ये पदार्थाः अस्माभिः अनुभवितुं न शक्यन्ते। अतः अयम् आवरणात्मा। चाक्षुषज्ञानविरोधी, यदा आलोक असम्बन्धो भवति पदार्थे तदानीं तत्र अन्धकारः झटिति उत्पद्यते। यदा अन्धकारः भवति तदानीं चाक्षुषं ज्ञानं न उत्पद्यते। अतः अन्धकारे वयं चक्षुषा रूपं ग्रहीतुं न शक्नुमः इति कृत्वा अस्य स्वरूपे इदमपि विशेषणं चाक्षुषज्ञानविरोधी इति। ततः उत्तरं वर्तमानं विशेषणम् आलोकनाश्यश्च। यदा आलोकः, आलोको नाम प्रकाशः इत्यर्थः, यदा प्रकाशसन्निकर्षः भवति तदानीं तमसः अन्धकारस्य नाशः दृष्टः। अस्य च उत्पत्तिः नाशः क्रमेण बहुकालं यावत् न भवति। यथा आकाशे नभोमण्डले वृष्टिकालादौ महाविद्युत् काचित् झटिति प्रकाशिता भवति, एकस्मिन्नेव क्षणे विनष्टापि भवति। तद्वत् आलोकाभावे अयम् अन्धकारः झटिति उत्पद्यते, झटिति तिरोहितमपि भवति। तिरोहितं नाम अदृश्यम् अन्तर्भूतं च भवति इति सिद्धान्तः। अतः अत्र एकम् उदाहरणं दर्शितमस्ति। महाविद्युदादिवत् अयम् अन्धकारः झटिति आविर्भवति, झटिति तिरोभवति इति सिद्धान्तः। तर्हि यदा सृष्टिक्रमः विचार्यते उपनिषत्सु तत्र अन्धकारः अपि अविद्यायाः सकाशात् उत्पद्यते इति वक्तव्यं खलु। परन्तु यदा सृष्टिक्रमं पश्यामः तत्र अन्धकारस्य निमेषः नास्ति। यदि अविद्यायाः एव सकाशात्
अन्धकारोऽपि उत्पन्नः स्यात् तर्हि अन्धकारस्यापि सृष्टिक्रमे निरूपणम् अपेक्षितं खलु इति कश्चन प्रश्नः भवितुमर्हति। अतः तत् प्रश्नं मनसि निधाय उत्तरं वदन्ति। संसारहेतुदेह उपादानत्व अभावाच्च न श्रुतिषु सृष्टिक्रियायाम् आम्नातः इति अविरोधः। अग्रे सूक्ष्मसृष्टिः स्थूला च सृष्टिः क्रियते। तत्र शरीरस्य उपादानभूतेषु अवयवेषु अन्धकारस्य अन्तर्भावः नास्ति। तर्हि यस्य निरूपणं कृत्वा अनन्तरम् अपवादत्वेन प्रलयो वा निरासः वा प्रदर्शनीयः अस्ति तस्मिन् समुदाये अन्धकारस्य प्रवेशः नापेक्षितः वर्तते। तदुक्तं संसारहेतुभूतदेह उपादानत्वम् अन्धकारे नास्ति। संसारहेतुः भवति देहः, देहः शरीरं, शरीरस्य अवयवेषु 17 अवयवाः पश्चात् प्रदर्श्यन्ते, तेषु अन्धकारस्य अन्तर्भावः नास्ति। अतः देह उपादानत्वम् अन्धकारस्य नास्ति इति कृत्वा तस्य निरूपणं व्यर्थं भवति इति मत्वा श्रुतिषु सृष्टिप्रक्रियायाम् अन्धकारस्य आम्नानं निरूपणं न कृतम् इति कृत्वा कोऽपि विरोधः नास्ति। इत्येवं तमसः कुत्र अन्तर्भावः इति प्रदर्शनं कृतम्। एतदनन्तरं प्रसिद्धौ पदार्थौ भवतः दिक् कालश्च। अन्यस्मिन् दर्शने दिगपि अन्यद्रव्यं कालोऽपि अन्यः पदार्थः अन्यद्रव्यम् इति रूपेण निरूपणं दृश्यते। परन्तु पञ्चसु एव भूतेषु अत्र दिशः कालस्य च अन्तर्भावं प्रदर्शयन्ति। पञ्चभूतेषु दिशः अन्तर्भावः, कालस्य अन्यत्र अन्तर्भावः प्रदर्श्यते। पश्यामः। दिक्कालौ तु अप्रामाणिकत्वात् न उक्तौ। अप्रामाणिकौ इत्यस्य अयमाशयः प्रसिद्धपदार्थव्यतिरेकेण अनयोः पृथक् अवस्थाने प्रामाण्यं नास्ति इति। तर्हि दिक् नामका या व्यवह्रियते तस्याः निराकरणं कर्तुं न शक्नुमः। कुत्रचित् तस्य अन्तर्भावः प्रदर्शनीयः। एवं कालोऽपि व्यवह्रियते, तर्हि तस्य कुत्र अन्तर्भावः इति चेत् तत् प्रदर्शनं कुर्वन्ति। आकाशस्य एव दिग्व्यवहारजनकत्वसम्भवात् दिशश्रोत्रमितिश्च श्रुतेः। आकाशः एव दिक्त्वेन व्यवह्रियते। लोके यदा हस्तविन्यासादिः क्रियते, का दिक् इत्यादि प्रश्ने जाते उत्तरत्वेन यत्र अङ्गुलिन्यासादिः क्रियते आकाशस्थाने एव तत् प्रदर्शनं द्रष्टुं शक्नुमः। अतः लोके दिशः व्यवहारः आकाशः एव भवति इति कृत्वा आकाशः दिशः आकाशे एव अन्तर्भावः। किञ्च दिशश्रोत्रम् इति श्रुतिरपि अत्र प्रमाणीभूता। श्रोत्रं नाम आकाशः एव यदि कर्णशष्कुल्याद्यवच्छिन्नो भवति तादृशः आकाशः श्रोत्रमित्युच्यते। स च श्रोत्रः तच्च श्रोत्रं दिशः सकाशादुत्पद्यते इति श्रुतिः वदति। तर्हि श्रोत्रस्य नाभसत्वं नाम आकाशात्मकत्वम् अङ्गीक्रियते चेत् आकाशादेव अयम् उत्पन्नः भवेत्। आकाशस्यैव कश्चन औपाधिकः भेदः चेत् सः आकाशादेव जायते। दिशः सकाशादुत्पन्नः चेत् दिशः श्रोत्रं दिशां श्रोत्रस्य उपादानत्वं वक्तव्यम् अथवा कारणत्वं वक्तव्यम्। अतः श्रोत्रं यदि नभोरूपं तर्हि दिशः अपि नभः एव इति आकाशे दिशाम् अन्तर्भावः क्रियते। अन्यः पदार्थः प्रसिद्धः कालः। कालस्तु अविद्या एव। कालस्य अविद्यायामेव अन्तर्भावं कुर्वन्ति। किमर्थम् इति चेत् कालस्य स्वरूपम् इदमपि प्रसिद्धं यत् कालः सर्वाधारः इति। अस्मन्मते च अविद्या एव सर्वाधारभूता। अतः कालस्य सर्वाधारत्वसाम्यात् अविद्यायामेव अन्तर्भावः प्रदर्श्यते। तदुच्यते तस्याः एव सर्वाधारत्वात् कालः अविद्या एव इति विवेकः। तानि च इत्यनेन एतावत्पर्यन्तं निरूपितानि पञ्चमहाभूतानि यानि सन्ति एतानि कांश्चन संज्ञाः प्राप्नुवन्ति। एतानि सूक्ष्माणि अपञ्चीकृतानि पञ्चमहाभूतानि इत्युच्यन्ते। एतानि एव अमूर्ताख्यानि। आदौ दृश्यपदार्थविवेककाले उक्तम् अव्याकृतं मूर्तम् अमूर्तमिति। तत्र अमूर्तम् इति पदार्थविभागे एतेषां पञ्चमहाभूतानां सूक्ष्माणां
अपञ्चीकृतानाम् अन्तर्भावः। अपञ्चीकृतानाम् इत्यस्य कः आशयः इति पश्चात् वदामि। तानि पञ्चमहाभूतानि अव्याकृतम् अमूर्तम् इति शब्देन विवक्षितानि भवन्ति। तद् उच्यते पञ्चमहाभूतानि अमूर्ताख्यानि कारणैक्यात् सत्वरजस्तमो गुणात्मकानि सत्त्वांशप्राधान्येन ज्ञानक्रियाशक्त्यात्मकम् एकं स्वच्छद्रव्यं चित्ररूपम् इव मिलित्वा जनयन्ति। महाभूतानाम् उत्पत्त्यनन्तरम् अन्तःकरणम् उत्पद्यते। अन्तःकरणं कथमुत्पद्यते इति प्रक्रिया अत्र आचार्यैः प्रदर्शिता। पञ्चसु महाभूतेषु अपि त्रयः गुणाः निहिताः सन्ति। सत्त्वं, रजः, तमः इति ते त्रयः गुणाः। एतेषां त्रयाणां गुणानां सत्त्वेपि यदा सत्त्वगुणः प्रधानो भवति तदानीं ज्ञानशक्तिः क्रियाशक्तिश्च इति द्वाभ्यां शक्तिभ्यां मिलित्वा अथवा तत्तच्छक्तिरूपेण पञ्चापि महाभूतानि एकं द्रव्यमुत्पादयन्ति। इदं द्रव्यं कीदृशम् इति चेत् इदं स्वच्छं भवति। स्वच्छम् इति कृत्वैव चैतन्यप्रतिबिम्बे यदा निरूपणं कुर्मः तदानीम् उपाधित्वं वक्तुं शक्यते। तादृशमिदं स्वच्छद्रव्यम् उत्पादयन्ति। कथमुत्पादयन्ति? यथा शुक्लरूपं, रक्तरूपं, नीलरूपम् इति बहूनि रूपाणि मिलित्वा एकं चित्ररूपं जनयन्ति। तद्वत् अत्र ज्ञानक्रियाशक्तिभ्यां तत्प्राधान्येन सत्त्वांशप्राधान्येन पञ्चमहाभूतानि मिलित्वा एकं द्रव्यम् उत्पादयन्ति इति विवेकः। तदेव पङ्क्तौ पश्यामः। एतानि महाभूतानि सत्त्वरजस्तमो गुणात्मकानि सत्त्वांशप्राधान्येन ज्ञानक्रियाशक्त्यात्मकम् एकं स्वच्छद्रव्यं चित्ररूपमिव मिलित्वा जनयन्ति। अत्र जननप्रक्रियायां दृष्टान्तत्वेन चित्ररूपमिति उदाहरणं दर्शितं। तावदेव अत्र साम्यं स्वीकर्तव्यम्। तस्य च ज्ञानशक्तिप्रधानांशः अन्तःकरणम्। एकं द्रव्यमित्युत्पादयन्ति तदेव द्रव्यं द्विधा व्यवह्रियते। तत्र शक्तिद्वयमपि वर्तते, ज्ञानशक्तिरपि वर्तते, क्रियाशक्तिरपि वर्तते। यदा ज्ञानशक्तिप्रधानं भवति तदेव द्रव्यम् अन्तःकरणम् इत्युच्यते। यदि तस्मिन्नेव द्रव्ये क्रियाशक्तिः प्रधानीभूता भवति तदानीं तद्द्रव्यं प्राणः इत्युच्यते। अन्तःकरणेपि पुनः द्विधा विवेकः वर्तते। अन्तःकरणमेव बुद्धिः मनः इति उच्यते। तस्य च विवेकं वयं वेदान्तसारे वा परिभाषायां वा द्रष्टुं शक्नुमः। तत्र अन्तःकरणस्य चातुर्विध्यमपि प्रदर्शितं द्रष्टुं शक्यते। तत्र यदा सङ्कल्पविकल्पाध्यात्मिका वृत्तिः भवति तेन रूपेण भवति अन्तःकरणं, तदानीं मनः इत्युच्यते। निश्चयाकारः अस्ति चेत् तदेव अन्तःकरणं बुद्धिः इत्युच्यते इति विचाराः सन्ति। तत्रैव अहङ्कारः चित्तम् इत्यनयोः अपि अन्तर्भावं वयं द्रष्टुं शक्नुमः। अन्ततो गत्वा अस्मिन् एकस्मिन् स्वच्छद्रव्ये यदा ज्ञानशक्तिः प्रधाना भवति तदानीमेव इदं द्रव्यम् अन्तःकरणम् इत्युच्यते। यदा अत्र क्रियाशक्तिः प्रधानीभूता भवति तदानीं प्राणः इत्युच्यते। वयम् अन्यत्र सृष्टिप्रक्रियायां कञ्चन विलक्षणं क्रमं दृष्टवन्तः स्याम, परन्तु तेभ्यः प्रकरणग्रन्थेभ्यः अपि प्राचीनभूतः अयं ग्रन्थः इति कृत्वा अत्र यः क्रमः निरूपितः अस्ति अस्य तदपेक्षयापि प्रामाण्यम् अधिकमस्ति इति किञ्चित् विमृष्टव्यं वर्तते। पश्यन्तु, तस्य च नाम यत् स्वच्छद्रव्यं महाभूतेभ्यः उत्पन्नं तस्य ज्ञानशक्तिप्रधानांशः अन्तःकरणं, तच्च बुद्धिः मनः इति द्विधा उच्यते। अनन्तरं क्रियाशक्तिप्रधानांशः प्राणः। अयञ्च प्राणः पञ्चधा वर्तते। इदम् अत्यन्तं प्रसिद्धं वर्तते। प्राणः पञ्चविधः। प्राणोपानव्यानोदानसमानरूपः। नाम एकस्यापि प्राणस्य पञ्चधा विवेकः क्रियते। शरीरान्तः सञ्चारं यः करोति सः प्राणः।
भिन्ने भिन्ने स्थाने स्थित्वा भिन्नां भिन्नां संज्ञां प्राप्नोति। तत्र हृदि प्राणो गुदेपानः समानो न अभिसंस्थितः उदानः कण्ठदेशस्थो व्यानः सर्वशरीरकः इति कारिका अस्य विवेकं कर्तुं साहाय्यं करोति। यदि वायुः प्राणः हृदि तिष्ठति तदानीं प्राणः इत्येव संज्ञां प्राप्नोति। गुदस्थाने यदा तिष्ठति तदानीम् अपानः इति संज्ञां प्राप्नोति। नाभौ यदि स्थित्वा अन्नादिसमीकरणकार्यं करोति तदानीं समानः इति संज्ञां प्राप्नोति। स एव कण्ठदेशस्थो भवति चेत् उदानः इति संज्ञा। स च वायुः समग्रं शरीरम् अभिव्याप्य यदा तिष्ठति तदानीं व्यानः इति संज्ञा भवति इति एतेषाम् उत्पत्तिप्रकारः। तथा च अन्तःकरणस्य प्राणस्य प्राणभेदानां च सृष्टिः अस्माभिः इदानीं दृष्टा भवति। ततः उत्तरं वर्तते इन्द्रियाणाम् उत्पत्तिः। स च प्राणः पञ्चधा विभक्तः अस्ति। प्राणः अपानः व्यानः उदानः समानः इति। एवम् एकैकभूतेभ्यः ज्ञानक्रियाशक्तिभेदात् प्रत्येकमिन्द्रियद्वयं जायते। एकैकस्मात् महाभूतात् ज्ञानक्रियाशक्तिभेदेन एकैकमिन्द्रियम् उत्पद्यते। ज्ञानशक्तिप्राधान्येन पञ्च इन्द्रियाणि उत्पद्यन्ते, क्रियाशक्तिप्राधान्येन पञ्च इन्द्रियाणि उत्पद्यन्ते। यानि इन्द्रियाणि ज्ञानशक्तिप्राधान्येन उत्पद्यन्ते तानि वयं ज्ञानेन्द्रियाणि इति वयं व्यवहारं कुर्मः। यानि च इन्द्रियाणि क्रियाशक्तिप्राधान्येन रजोंशेभ्यः उत्पन्नानि भवन्ति तानि कर्मेन्द्रियाणि इति व्यवहारं कुर्मः। अत्र मिलित्वा एव एकस्मात् भूतात् महाभूतात् इन्द्रियद्वयम् उत्पद्यते इति क्रमेण वदन्ति। अस्य विवेकः अस्माभिः सम्यक् ज्ञातव्यः भवति। आदौ पङ्क्तिं पठामि, तदनन्तरं तत्र किञ्चित् ग्राफ् अस्ति तत् प्रदर्शयामि, सुलभतया अवगन्तुं शक्यते। पश्यन्तु, एवम् एकैकभूतेभ्यः ज्ञानक्रियाशक्तिभेदात् प्रत्येकमिन्द्रियद्वयं जायते। इन्द्रियद्वयं जायते नाम आकाशात् एकं ज्ञानेन्द्रियम् उत्पद्यते, एकं कर्मेन्द्रियम् उत्पद्यते। वायोः सकाशात् एकं ज्ञानेन्द्रियम् एकं कर्मेन्द्रियम् इति सर्वत्र विवेकः। पश्यन्तु, आकाशात् श्रोत्रवाचौ, श्रोत्रेन्द्रियं ज्ञानेन्द्रियं, वागिन्द्रियं कर्मेन्द्रियं। वायोः त्वक्पाणी, त्वगिति ज्ञानेन्द्रियं, पाणिः हस्तौ इति कर्मेन्द्रियं। तेजसः सकाशात् चक्षुष्पादौ, चक्षुरिति ज्ञानेन्द्रियं, पादाविति कर्मेन्द्रियम्। अद्भ्यः रसनपायू, रसनेन्द्रियं भवति ज्ञानेन्द्रियं, पायुः इति कर्मेन्द्रियं। पृथिव्याः सकाशात् घ्राण उपस्थौ उत्पद्येते। घ्राणः इति ज्ञानेन्द्रियम्, उपस्थमिति कर्मेन्द्रियम् इति विवेकः। पश्यन्तु, एकैकस्मात् भूतात् एकैकम् इन्द्रियम् उत्पन्नमस्ति। अत्र विवेकेन प्रदर्शितवान्। आकाशात् श्रोत्रं, वायोः त्वक्, अग्नेः चक्षुः, अद्भ्यः जिह्वा, जिह्वा नाम रसनं, पृथिव्याः सकाशात् घ्राणेन्द्रियम्। एवं पञ्च ज्ञानेन्द्रियाणि उत्पद्यन्ते। तथैव पञ्च कर्मेन्द्रियाणि। आकाशात् वागिन्द्रियं, वायोः पाणिः, अग्नेः सकाशात् पादौ, अपाम् अद्भ्यः सकाशात् पायुः, पृथिव्याः सकाशात् उपस्थमिति पञ्च कर्मेन्द्रियाणि भवन्ति। अत्र प्रत्येकम् इन्द्रियस्य एकैकः विषयः भवति, एकैका देवता च भवति। तत् कथमिति ग्रन्थे पश्यामः। अत्र अन्यदपि किञ्चित् मतं विमृश्य आचार्यैः निरूपणं क्रियते।
पश्यन्तु, केचिद् वदन्ति पादः नाभसः इति। नाभसः नाम नभसः सकाशात् उत्पन्नः इति। किमर्थम् इति चेत् शब्दव्यञ्जक इन्द्रियत्वेन श्रोत्रवत् वाचः नाभसत्वं वक्तुं शक्यते इति। एकं क्षणम्। पादः नभसः सकाशात् उत्पद्यते इति केचिद् वदन्ति। तदानीं इति केषाञ्चन एकः अभिप्रायः। तत्र वागिन्द्रियमपि नभसः सकाशादेव उत्पद्यते इत्यत्र युक्तिं प्रदर्शयितुम् अग्रिमा पङ्क्तिः वर्तते। शब्दव्यञ्जक इन्द्रियत्वेन श्रोत्रवत् वाचः अपि नाभसत्वम्। अनन्तरं पादः तेजसः सकाशात् उत्पद्यते इत्यत्र युक्तिं दर्शयितुम् अग्रिमा पङ्क्तिः वर्तते। यथा चक्षुषी अग्निसम्बन्धः अग्निजन्यत्वं द्रष्टुं शक्नुमः, तत्र पादः अपि तेजसः सकाशात् उत्पद्यते इत्यत्र काचित् युक्तिः निरूप्यते। आयुर्वेदादि अवलोकने ज्ञायते पादचिकित्सा क्रियते चेत् चक्षुषि स्वास्थ्यं लभ्यते। चक्षुषः आरोग्यं सम्पादयितुं पादचिकित्सा दृष्टा इति कृत्वा पादस्य चक्षुर्वदेव तेजोजन्यत्वं वक्तुं शक्नुमः। पादचिकित्सया चक्षुषः स्वास्थ्यदर्शनात् चक्षुर्वत् यथा चक्षुरिन्द्रियं तेजसः सकाशात् उत्पद्यते तथा पादमपि तेजसः सकाशात् उत्पद्यते इत्यत्र युक्तिः वर्तते इति कृत्वा अयमिदानीं क्रमः यः उक्तः सः समीचीनः। इदानीं कश्चन प्रश्नो भवति। किमर्थं नाम उपनिषत्सु काश्चन श्रुतयः एवं निरूपणं कुर्वन्ति, तेजोमयी वागिति। अन्नमयं मनः, अपोमयः प्राणः, तेजोमयी वागिति। तर्हि तेजोमयी वाक् इति यदा विभागः क्रियते तदानीं वागिन्द्रियं तेजसः सकाशात् उत्पद्यते इति वक्तव्यं। वागिन्द्रियम् आकाशात् उत्पद्यते इति प्रकृते उच्यते। तर्हि कथमत्र योजना कर्तव्या इति चेत् तत्र समाधानं कुर्वन्ति। तेजोमयत्वश्रुतिस्तु मनसः पञ्चभूतकार्यस्यापि अन्नमयत्वश्रुतिरिव तदुपकार्यतया व्याख्येया इत्याशयः। कः आशयः? आदौ दृष्टान्तं पश्यामः। अन्नमशितं त्रेधा विधीयते, तस्य स्थविष्ठो धातुः तत्पुरीशं भवति, यो मध्यमस्तन्मांसं योनिष्ठस्तन्मनः इति काचित् श्रुतिरस्ति छान्दोग्योपनिषत्। तत्र मनः अन्नमयम् इत्युच्यते। मनः वस्तुतः पञ्चभूतकार्यं भवति, इदानीमेव निरूपितं। तर्हि पञ्चभूतकार्यत्वम् अस्ति चेदपि श्रुतिः केवलम् अन्नमयम् इति वदति। तर्हि तत्र श्रुतेः यथाश्रुतार्थः स्वीकर्तव्यो वा इति जिज्ञासायाम् उच्यते। यथाश्रुतार्थः न स्वीकर्तव्यः, परन्तु यदा अन्नादीनां खादनं कुर्मः तदानीं मनसि तस्य उपचयो भवति। अतः अन्नकृत उपचयवत्वं मनसः अस्ति इति कृत्वा तदुपकार्यतया पृथिवी क्षम्यताम् अन्नम् अस्य उपकारकमिति कृत्वा अन्नमयं मनः इति वक्तुं शक्नुमः। तद्वत् तेजः पदार्थः यदि अस्माभिः स्वीक्रियते, उदाहरणार्थं घृतम् इत्यादिकं, तत्स्वीकारेण वाचः स्पष्टता दृढता च भवति। अतः तेजोमयी वाक् इत्यत्र तेजोपकारकत्वं मनसि निधाय तत्प्रभवत्वं वागिन्द्रियस्य उक्तम् इत्येव योजना करणीया। अतः श्रुतिविरोधः अत्र न सम्भवति। वागिन्द्रियम् आकाशादेव जायते इति विवेकः। इत्थं पञ्चभिः भूतैः पञ्च इन्द्रियाणाम् उत्पत्तिः दर्शिता। अत्र सङ्गतित्वेन यदा
मनसः पञ्चभूतकार्यात्मकत्वम् इत्युक्तम्। अत्र प्रश्नं कुर्वन्ति, मनसः पञ्चभूतकार्यत्वे किमपि प्रमाणमस्ति वा इति। अतः तत्र अग्रिमा पङ्क्तिः आचार्यैः लिख्यते, मनसश्च पञ्चभूतगुणग्राहकत्वेन तद्वत्त्वनिश्चयात् पञ्चभूतात्मकत्वम् इत्यन्यदेतत्। पञ्चमहाभूतानां ये गुणाः सन्ति तेषां ग्राहकं भवति मनः अपि। तत्र पञ्चभूतगुणाः सन्ति, गन्धरसरूपस्पर्शशब्दाः, तेषां ग्राहकं पञ्चभूतगुणग्राहकम् इति अत्र योजना। इत्युक्तौ तेषां सर्वेषामपि अपरोक्षं ज्ञानम् उत्पादयितुं मनः सहकारी जनकम् इति कृत्वा पञ्चभूत असाधारणगुणप्रत्यक्षजनकत्वं मनसः वर्तते इति कृत्वा मनः पञ्चभूतात्मकम् इति वक्तुं शक्यते इति अत्र प्रकृते सङ्गतित्वेन एव लब्धः विषयः। तस्य स्पष्टीकरणार्थम् एतादृशं वाक्यमत्र योजितं भवति। एवं पञ्चभूतानि निरूपितानि, पञ्चभूतानां के कानि कानि इन्द्रियाणि पृथक्तया उत्पद्यन्ते इत्यपि दर्शितम्। इदानीम् अत्र एतेभ्यः सर्वेभ्यः अपि एकैका देवता भवति, सा देवता अपि अत्र क्रमेण उच्यते। एतेषाम् अधिष्ठातारः देवाः अपि ज्ञानक्रियाशक्तिप्रधानाः उच्यन्ते। दिगग्नी वातेन्द्रौ आदित्यविष्णु वरुणमित्रौ अश्विप्रजापती इति अत्र उक्तमस्ति। क्रमेण प्रदर्शनं करणीयम्, अतः अत्र चित्रं किञ्चित् प्रदर्श्यते। ज्ञानेन्द्रियाणां कर्मेन्द्रियाणां च पृथक् पृथक् देवता व्यवस्था वर्तते। अत्र मिलित्वा उक्तमिति कृत्वा काचित् योजना करणीया। सा योजना अत्र मया कृता वर्तते। श्रोत्रेन्द्रियस्य देवता भवति दिक्, त्वगिन्द्रियस्य देवता भवति वातः, चक्षुषः देवता अर्कः, रसनस्य देवता भवति वरुणः, घ्राणेन्द्रियस्य देवते भवतः अश्विनौ इति द्वौ देवते। एवं कर्मेन्द्रियाणामपि विभागः। कर्मेन्द्रियेषु कथम् इति चेत् वागिन्द्रियस्य अग्निः देवता, पाणेः इन्द्रः देवता, पादयोः विष्णुः देवता। कुत्रचित् वयम् उपेन्द्रः इति शब्दमपि श्रुतवन्तः स्याम। उपेन्द्रो नाम विष्णुरेव। पायोः देवता भवति मित्रः, उपस्थस्य देवता भवति प्रजापतिः। इत्थं 17 इन्द्रियाणां निरूपणं वयम् अत्र पश्यामः। 17 अवयवानां पश्यन्तु। तत्र ज्ञानशक्तिसमष्टिः अन्तःकरणं, क्रियाशक्तिसमष्टिः प्राणः। इदं पूर्वमेव उक्तं। ज्ञानशक्तिप्राधान्येन अन्तःकरणमित्युच्यते, क्रियाशक्तिप्राधान्यः अंशः प्राणः इति। शब्दस्पर्शरूपरसगन्धग्राहकाणि श्रोत्रत्वचक्षु रसनघ्राणाख्यानि पञ्च ज्ञानेन्द्रियाणि। अत्र एकैकस्य इन्द्रियस्य एकैकः विषयः प्रदर्शितः अस्ति। शब्दः श्रोत्रस्य, स्पर्शः त्वचः, रूपं चक्षुषः, रसः रसनस्य, गन्धः घ्राणस्य इति पञ्च इन्द्रियाणां पञ्च विषयाः सन्ति। त्वक्चक्षुषी स्वग्राह्यगुणाश्रयं द्रव्यमपि गृह्णीतः। पश्यन्तु, एते गुणाः धर्मस्थानीयाः। धर्माणाम् अथवा गुणानाम् एतेषाम् आश्रयः भवति कश्चन धर्मी अथवा द्रव्यम् इति। तस्य अपि ग्रहणं चक्षुषा त्वचा च क्रियते। अन्यानि इन्द्रियाणि यानि सन्ति, घ्राणं रसनम् एवं श्रोत्रम्, एतानि इन्द्रियाणि केवलं विषयं गृह्णन्ति, विषयाश्रयं न गृह्णन्ति इति व्यत्यासः। अपि च अन्यस्मिन् दर्शने शब्दः एव कर्णपथपर्यन्तम् आयाति इति कश्चन विचारः वर्तते। तस्य अङ्गीकारः अस्ति चेदपि श्रोत्रेन्द्रियमपि विषयदेशपर्यन्तं गच्छति इति व्यवस्था। अतः तत्सिद्धान्तं विशेषेण वदन्तः वेदान्तिनः, यथा चक्षुरिन्द्रियं रूपस्थानमेव गत्वा रूपं गृह्णाति, एवं श्रोत्रेन्द्रियमपि विषयदेशपर्यन्तं गच्छति। श्रोत्रेन्द्रियस्य विषयः शब्दः, तर्हि शब्दः यस्मिन् स्थाने उत्पद्यते तत् स्थानपर्यन्तम् इन्द्रियं श्रोत्रेन्द्रियं स्वयमेव गत्वा विषयं गृह्णाति इति आशयः। तदग्रिमपङ्क्तौ अभिव्यज्यते।
श्रोत्रमपि चक्षुर्वद् गत्वा शब्दग्राहकं दूरे शब्दः इति प्रत्ययात्। अत्र दूरे शब्दः इति प्रत्ययात् इति पञ्चम्यन्तत्वेन प्रयोगः कृतः अस्ति खलु। अत्र किञ्चित् अनुमानं द्रष्टुं शक्यते। अयं शब्दः, अयं श्रुतः शब्दः दूरस्थः विलक्षणध्वनिविशिष्टत्वात् इति अनुमानस्य प्रकारः। अत्र अन्यः कश्चन विचारः प्रवर्तते। अतः सिद्धान्तस्तु अयं भवति, यथा चक्षुः रूपग्रहणार्थं रूपदेशपर्यन्तं गच्छति तद्वत् श्रोत्रेन्द्रियमपि विषयदेशपर्यन्तं गच्छति इति आशयः। इदं वयं परिभाषादिष्वपि विशेषेण द्रष्टुं शक्नुमः। इदानीं पञ्च ज्ञानेन्द्रियाणां विषयः यथा उक्तः तथा पञ्चकर्मेन्द्रियाणामपि विषयाः उच्यन्ते। वचनादानगतिविसर्गानन्दजनकानि वाक्पाणिपादपाय उपस्थाख्यानि पञ्च कर्मेन्द्रियाणि। पश्यन्तु, यथा पञ्चानां ज्ञानेन्द्रियाणां विषयाः भवन्ति तथा कर्मेन्द्रियाणामपि विषयाः भवन्ति। एकैकस्य एकैकः विषयः भवति। स च विषयः अत्र प्रदर्शितः अस्ति। वागिन्द्रियस्य क्रिया भवति अथवा विषयः भवति वचनं। पाणि इन्द्रियस्य विषयः भवति आदानं, स्वीकारः इत्यर्थः। पादयोः विषयः भवति गमनं। पायोः विषयः भवति विसर्गः, विसर्जनम्। उपस्थस्य विषयः भवति आनन्दः इति। एवं रूपेण पञ्चकर्मेन्द्रियाणामपि विषयाः अत्र क्रमेण निरूपिताः दृश्यन्ते। एतत् सर्वं मिलित्वा सप्तदशकं लिङ्गं ज्ञानशक्तिप्राधान्येन हिरण्यगर्भः इति क्रियाशक्तिप्राधान्येन सूत्रमिति च उच्यते। पश्यन्तु, एतेषां अङ्गानां समुदायं कुर्मः चेत्, मेलनं कुर्मः चेत् 17 अवयवाः सम्पद्यन्ते। मनः, पञ्च ज्ञानेन्द्रियाणि, पञ्च कर्मेन्द्रियाणि, पञ्च प्राणाः, बुद्धिः, मनः इति 17 अवयवाः। एतेषां समवायः मिलित्वा हिरण्यगर्भः इत्यपि संज्ञां प्राप्नोति, सूत्रम् इत्यपि संज्ञां प्राप्नोति। कदा इति चेत् यदा अस्मिन् समुदाये ज्ञानशक्तिः प्रधाना भवति तदानीं हिरण्यगर्भः इत्युच्यते। तत्र हिरण्यगर्भः इत्यस्य व्याख्यानं यदा पश्यामः, हिरण्यमिव प्रकाशजनकः ज्ञानशक्तिरूपः गर्भः यस्य सः हिरण्यगर्भः। अत्र हिरण्यः इति शब्देन प्रकाशसामान्यं स्वीकृत्य ज्ञानं प्रकाशते इति विचार्य हिरण्यगर्भः इति संज्ञा। एवं क्रियाशक्तिप्राधान्येन अस्यैव समुदायस्य सूत्रम् इत्यपि संज्ञां द्रष्टुं शक्नुमः। वेदान्तसारे च प्राणः इत्यपि संज्ञा अत्रैव प्रदत्ता दृश्यते। अयम् अमूर्तपदार्थः कार्यत्वात् व्यष्टौ समष्टौ च जीवोपाधिरेव। पश्यन्तु, इदानीं यद् निरूपितं 17 लिङ्गम् इदं समष्टिव्यष्टिभेदेन विभज्यते। समष्टौ अपि इदमेव अवच्छेदकं भवति, जीवस्यापि इदमेव अवच्छेदकं भवति इति विवेकः। तानि च तथा भूतानि भोगायतनं शरीरं भोग्यञ्च विषयम् अन्तरेण भोगं जनयितुम् अशक्नुवन्ति, जीवकर्मप्रयुक्तत्वात् स्थौल्याय पञ्चीकृतानि भवन्ति। तत्र च प्रत्येकं पञ्चभूतानि द्विधा विभज्यन्ते। पश्यन्तु, पूर्वमुक्तं पञ्चमहाभूतानि अपञ्चीकृतानि इति। किमर्थमिति चेत् पञ्चीकरणम् इति एका प्रक्रिया वर्तते। पञ्चीकरणमिति एका प्रक्रिया। पञ्चीकरणप्रक्रियायाम् एतेषामेव भूतानां व्यवहारयोग्यता सम्पाद्यते। यावत्पर्यन्तं शरीरं नास्ति, शरीरेण उपभोक्तुं विषयाः न सन्ति, तावत्पर्यन्तं एतेषां कोऽपि उपकारः नास्ति, जीवस्य भोगः न सम्भवति। भोगो नाम सुखदुःख अन्यतर अनुभवः। अयं तदा एव सम्भवति यदा भोगं कर्तुं विषयाः भवन्ति, भोगं कर्तुम् अधिष्ठानं च भवति। अधिष्ठानं च शरीरं, स्थूलं शरीरमपेक्षितं, स्थूलाः विषयाः अपेक्षिताः। अतः तेषाम् उत्पादनार्थम् एतेषां पञ्चभूतानां मिश्रणं किञ्चित् अङ्गीक्रियते। पञ्चानामपि भूतानां केनचित् प्रकारेण परस्परम् अन्वयः पञ्चीकरणम् इत्युच्यते। पञ्चीकरणस्य प्रक्रिया निरूप्यते। पङ्क्तिं पश्यन्तु।
तानि च तथा भूतानि नाम महाभूतानि अपञ्चीकृतानि सूक्ष्मरूपाणि भूतानि सूक्ष्मशरीरम् उत्पाद्य तदनन्तरं भोगायतनं शरीरं भोग्यं च विषयम् अन्तरेण। भोगायतनं शरीरम् इत्यस्य विशेषणं, भोग्यम् इति विषयस्य विशेषणम्। इदं द्वयं विना भोगं जनयितुं न शक्नुवन्ति। अतः जीवकर्मप्रयुक्तत्वात् स्थौल्याय पञ्चीकृतानि भवन्ति। जीवस्य कर्मणः नाशः भवेत् नाम उपभोगेनैव तस्य नाशः। तथा च सः अनुभवः भवेत् नाम शरीरमपेक्षितं, विषयाश्च अपेक्षिताः। तदर्थं पञ्चीकरणं निरूप्यते। पञ्चीकरणं नाम किं पश्यन्तु। प्रत्येकं पञ्चभूतानि द्विधा विभज्यन्ते। तत्र एकैकः भागः चतुर्था विभज्यते। तद्भागचतुष्टयञ्च स्वभागं विहाय इतरभूतचतुष्टय अर्धभागेषु प्रविशति इति स्वस्य अर्धभागेन इतरेषाम् अष्टमभागेन च पञ्चीकरणात् मेलने अपि आधिक्यात् आकाशादिशब्दप्रयोगः इति पङ्क्तिः वर्तते। सुलभतया वदामि। पञ्चभूतानि सन्ति। पञ्चानामपि भूतानाम् आदौ द्विधा विभागः कर्तव्यः। द्विधा विभागं कृत्वा पञ्च अर्धभागाः सन्ति, पञ्च अर्धभागाः सन्ति। प्रथमेषु पञ्चसु अर्धभागेषु पुनः चत्वारः विभागाः कर्तव्याः। आकाशस्य इदानीम् एकः अर्धभागः वर्तते, चत्वारः अष्टमांशाः वर्तन्ते। ये चत्वारः अष्टमांशाः सन्ति तान् अष्टान् अपि अंशान् इतरेषु भूतेषु योजना करणीया। एवं प्रत्येकं वायोः, अग्नेः, अपां, पृथिव्याः सर्वस्यापि भूतस्य द्विधा विभागम् एकदा कृत्वा एकस्मिन् अर्धभागे चत्वारि विभागं कृत्वा अन्यत्र योजनां कुर्मः चेत् एकैकस्मिन्नपि समुदाये अर्धं तस्य भूतस्य प्रधानः अंशः भवति। इतोपि अर्धभागे चतुर्णां भूतानाम् अष्टमः अंशः भवति। अष्टमः अंशः इत्युक्तौ पूर्णं स्वीकृत्य अष्टमः अंशः इत्याशयः। तर्हि तादृशस्य इतरस्यापि भूतस्य भावः अंशः तत्र अन्तर्भवति इति कृत्वा तदानीं पञ्चीकरणम् इत्युच्यते। पञ्चानां भूतानाम् एकत्रीकरणम्, एकत्र योजना, पञ्चीकरणम् इत्याशयः। तथा च एवं तत्र चिन्तनं कर्तुं शक्नुमः। किञ्चित् रेखाविन्यासः दृश्यते। पञ्चभूतानि सन्ति। पञ्चानामपि भूतानाम् आदौ अर्धभागः करणीयः। तथा च एकैकस्मिन्नपि भूतेषु अर्धः भागः लभ्यते। अवशिष्टे अर्धभागे पुनः चत्वारः विभागाः कर्तव्याः। चतुरः अपि भागान् अन्येषु भूतेषु योजयेत् सः। अन्येषां चतुर्णामपि अंशानाम् इतरस्मिन् भूते योजना भवति। तथा च एकैकस्मिन्नपि भूते अर्धः भागः तस्य भूतस्य प्रधानांशः भवति, अन्येषाम् अल्पः अंशः भवति इति कृत्वा तत्र सर्वस्यापि भूतस्य स्वस्वनाम्ना उच्चारणमपि कर्तुं शक्नुमः। नाम कदाचित् सन्देहः स्यात्, पञ्चापि भूतानि एकत्र सन्ति चेत् किमिति नाम दातव्यम्? आकाशे अन्यान्यपि भूतानि सन्ति, तर्हि किमर्थम् आकाशः इति वक्तव्यं चेत् अधिकः अंशः आकाशस्य वर्तते, अतः आकाशः इति। तथा च इदानीम् अस्माभिः स्थूलरूपेण यानि भूतानि अनुभूयन्ते एतानि पञ्चीकृतानि भूतानि इति ज्ञातव्यम्। इत्थं पञ्चीकरणप्रक्रिया इदानीं प्रदर्शिता वर्तते। पुनः पङ्क्तिं पठामि। तत्र च नाम पञ्चसु सूक्ष्मभूतेषु प्रत्येकं पञ्चभूतानि द्विधा विभज्यन्ते। एकैकः भागः चतुर्धा विभज्यते। तद्भागचतुष्टयञ्च स्वभागं विहाय इतरभूतचतुष्टय अर्धभागेषु प्रविशति इति कृत्वा स्वस्य अर्धभागेन इतरेषाम् अष्टमभागेन च पञ्चीकरणात् पञ्चानां भूतानां मिश्रणं जायते इति कृत्वा मेलने अपि पञ्चीकरणं भवति इति कृत्वा पञ्चीकृतानि भूतानि सिद्ध्यन्ति। तथापि मेलने जाते अपि आधिक्यात् तस्मिन् भूते अधिकः भागः तस्य भूतस्य भवति इति कृत्वा आकाशादिशब्दप्रयोगः अपि सम्भवति इति अस्याः पङ्क्तेः आशयः वर्तते। अत्र प्रमाणत्वेन त्रिवृत्करणश्रुतिः दर्शयितुं शक्यते। केचन तु
पञ्चीकरणं नास्ति, त्रिवृत्करणमेव समीचीनम् इति अङ्गीकुर्वन्ति। तत्र प्रसिद्धतया वाचस्पतिमिश्रादयः एवम् अङ्गीकुर्वन्ति इत्यपि प्रथा वर्तते। तत्र पञ्चीकरणस्य श्लोकः कश्चन वर्तते, द्विधा विधाय चैकैकं चतुर्धा प्रथमं पुनः सस्वेतरद्वितीयांशैर्योजनात् पञ्चपञ्चते इति पञ्चदश्यां विद्यारण्यमुनिभिः अयं क्रमः एकस्यां कारिकायामेव सरलतया निरूपितः वर्तते। त्रिवृत्करणं नाम किम् इति चेत् त्रयाणां भूतानाम् एकत्र अन्वयः। यथा इदानीं पञ्चानां भूतानाम् अन्वयः प्रदर्शितः, तथा त्रयाणामेव भूतानाम् अन्वयः क्रियते चेत् तत् त्रिवृत्करणम् इत्युच्यते। किमर्थमिदम् उच्यते चेत् छान्दोग्योपनिषदि अयमेव क्रमः तत्र प्रदर्शितः। कथम् इति अत्र पश्यामः। अत्र च त्रिवृतं त्रिवृतमेकैकां करवाणी इति श्रुतिः वर्तते। ततश्च एतद्विषयवाक्यमन्तर्भाव्य ब्रह्मसूत्रेषु एकस्मिन् अधिकरणे त्रिवृत्कुर्वत उपदेशात् इति सूत्रमेकं रचितं वर्तते। तर्हि श्रुत्यनुसारेण सूत्रानुसारेण च तेजसः अपां भूमेश्च त्रयाणामेव भूतानां मिश्रणं त्रिवृत्करणम् इति आशयः। तर्हि एतेषां त्रयाणामेव मेलनं प्रतीयते। तत्र प्रतीतिप्रकारः अपि श्रुतौ दर्शितः अस्ति। अग्नेः यद् रोहितं रूपम्, अग्नेः यत् शुक्लं रूपम्, अग्नेः यत् कृष्णं रूपम् इति लौकिकम् अनुभवमपि प्रदर्श्य त्रयाणां भूतानाम् अत्र मिश्रणं प्रमाणितं वर्तते। अतः त्रिवृत्करणमेव समीचीनमिति केचिन् मन्यन्ते। परन्तु इतरयोः अपि भूतयोः अत्र कथम् उपसंहारः स्वीकारः कर्तव्यः इति कश्चित् विचारः करणीयः। इदं विचारम् अग्रिमकक्षायां पश्यामः।